सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। दशकं 54। त्वत्सेवोत्कः सौभरिर्नाम पूर्वं काळिन्द्यन्तर्द्वादशाब्धं तपस्यन् मीनव्राते स्नेहवान् भोगलोले तार्क्ष्यं साक्षात् ऐक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुदं तृक्षसूनुं मीनं कञ्चिद् जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवान् अत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियः क्ष्वेलदर्पात् सर्पारातेः कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्बोजभाजा पक्षक्षिप्तः तद्दुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षाः विक्षताः क्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वत्मनस्तेन जातम् काले तस्मिन् एकदासीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्धाम ग्रीष्मभीष्मोष्मतप्ताः गोपाला व्यापिबन् श्वेलतोयं नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन् अच्युत त्वं दयार्द्रः प्राप्योपान्तं जीवयाम् आसितद्राक् पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेषु इत्युत्थिता गोपसङ्गाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाक्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृहो सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दम् उद्यन्निनादाः रोमाञ्चोऽयं सर्वतो निःशरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देति उक्तो गोपैः नन्दितो वन्दितो भोः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैः अस्तरोगां स्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहादिनाथ। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।